श्रीमते रामानुजाय नमः। श्रीमते रामानुजाय नमः। श्रीमते रामानुजाय नमः। ओम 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 श्री परमात्मने नमः। श्री परमात्मने नमः। श्री परमात्मने नमः। श्रीमद्भगवद्गीता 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 अथ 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 द्वितीयोऽध्यायः। द्वितीयोऽध्यायः द्वितीयोऽध्यायः सांख्ययोगः। सांख्ययोगः सांख्ययोगः संजय उवाच संजय उवाच संजय उवाच तं तथा कृपयाविष्टम् तं तथा कृपयाविष्टम् तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् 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 विषीदन्तमिदं वाक्यम् विषीदन्तमिदं वाक्यम् विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। उवाच मधुसूदनः उवाच मधुसूदनः श्रीभगवानुवाच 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 कुतस्त्वाकश्मलमिदम् कुतस्त्वाकश्मलमिदं कुतस्त्वाकश्मलमिदम् विषमे समुपस्थितम् विषमे समुपस्थितम् विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अनार्घ्यजुष्टमस्वर्ग्यम् अनार्घ्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन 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 क्लैब्यं मास्मगमः पार्थ क्लैब्यं मा स्मगमः पार्थ क्लैब्यं मा स्मगमः पार्थ नैतत्त्वय्युपपद्यते नैयुद्व नैयुद्वप्य இல்ல नै नैतत्त्वयि नैतत्त्वय्युपपद्यते नैतत् तद्वय्युपपद्यते क्षुद्रं हृदय दौर्बल्यम् क्षुद्रं हृदय दौर्बल्यम् क्षुद्रं हृदय दौर्बल्यम् त्यक्त्वोत्तिष्ठ परन्तप। त्यक्तोत्तिष्ठ परन्तप त्यक्तोत्तिष्ठ परन्तप अर्जुन उवाच अर्जुन उवाच अर्जुन उवाच कथं भीष्ममहं संख्ये कथं भीष्ममहं संख्ये कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन द्रोणं च मधुसूदन द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि इषुभिः प्रतियोत्स्यामि इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन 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 रोमणನ್ನ ಸೇವಿಸಿಂಗೋಮ್ಮ. धन्यवादः महोदय धन्यवादः गुरुभ्यो ಧನ್ಯವಾದः. गुरुभ्यो ಧನ್ಯವಾದ. கிருஷ்ணமணிமா சேவிக்கிறீங்களா? சேவிக்கிறேன். गुरून् हत्वा हि महानुभावान् गुरून् हत्वा महानुभावान् गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके श्रेयो भोक्तुं वैश्यमपीह लोके श्रेयो भोक्तुं वैश्यमपीह लोके हत्वार्थकामांस्तु गुरूनिहैव अत्वार्थकामांस्तु गुरूनिहैव अत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्
भुञ्जीय भोगान् रुधिरप्रदिक्तान् भुञ्जीय भोगान् रुधिरप्रदिक्तान् न चैतद्विद्मः कतरन्नो गरीयः अचैतद्विद्म कदरन्नो करीयः अचैतद्विद्म कदरन्नो करीयः यद्वा जयेम यदि वा नो जयेयुः यत्त्वा जयेमि यदि वा नो जयेयुः यत्त्वा जयेमे यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामः यानेव हत्वा न जिजीविषामः यानेव हत्वा न जिजीविषामः एव स्थिताः प्रमुखे धार्तराष्ट्राः देवस्थिताः प्रमुखे धार्तराष्ट्राः देवस्थिताः प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहतः स्वभावः कार्पण्यदोषोपगतः स्वभावः कार्पण्यदोषोपगतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः पृच्छामि तां धर्मसम्मूढचेदाः पृच्छामि तां धर्मसम्मूढचेदाः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे यश्श्रेयसन्यानिश्चितं ब्रूहि तन्मे यच्छ्रेयस्यानिश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् शिष्यस्तेऽहं साधि मां त्वां प्रपन्नम् शिष्यस्तेऽहं साधि मां त्वां प्रपन्नम् न हि प्रपश्यामि ममापनुद्यात् न हि प्रपश्यामि ममापनुद्यात् न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धम् अवाप्य भूमावसपत्नं वृद्धम् अवाप्य भूमावसपत्नमृद्धम् राज्यं सुराणामपि चाधिपत्यम् राज्यं सुराणामि चाधिपत्यम् राज्यं सुराणामपि चाधिपत्यम् नन्ना சேவிச்சுங்கோமா தேங்க்யூ மாமா தேங்க்யூ லக்ஷ்மி கீர்த்திவாசன்மா சேவிக்கிறீங்களா सेविக்கிறேன் சுவாமி. சஞ்சய உவாச்ச सञ्जय उवाच सञ्जय उवाच एवमुक्त्वा हृषीकेशम् एवमुक्त्वा हृषीकेशम् एवमुक्त्वा हृषीकेशम् गुडाकेशः परन्तप गुडाकेशः परन्तपः गुडाकेशः परन्तपः न योत्स्य इति गोविन्दम् न योत्स्य इति गोविन्दम् न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः उक्त्वा तूष्णीं बभूवः उक्त्वा तूष्णीं बभूवः तमुवाच हृषीकेशः இங்க ஒண்ணு இருங்க சுவாமி. 10வது ஸ்லோகம். ஆமாமா, இல்ல எனக்கு பேஜ் இதாயிடுது. இன்னொரு வாட்டி சொல்லுங்க சுவாமி. तमुवाच हृषीकेशः तमुवाच हृषीकेशः तमुवाच हृषीकेशः प्रहसन्निव भारत प्रहसन्निव भारत प्रहसन्निव भारत सेनयोरुभयोर्मध्ये सेनयोरुभयोर्मध्ये सेनयोरुभयोर्मध्ये
विषीदन्तमिदं वचः विषीदन्तमिदं वचः विषीदन्तमिदं वचः